दशकं 31 नारायणाखिलगुरु भगवन्नमस्ते सर्वत्र गोविन्दनामसङ्कीर्तनं गोविन्द गोविन्द श्रीहरये नमः। प्रीत्या दैत्यस्तवतनुमः प्रेक्षणात् सर्वतापि त्वामाराध्यन् अजितरचयन् अञ्जलिं सञ्जगाद मत्त किं ते समभिलषितं विप्रसूनो वद त्वं व्यक्तं भक्तं भवनमवनीं वापि सर्वं प्रदास्ये तामक्षीणां बलिगिरमुपा कर्ण्यकारुण्यपूर्णोऽपि अस्योत्सेकं शमयितुमना दैत्यवंशं प्रशंसन् भूमिं पादत्रयपरिमितां प्रार्थयामासि तत्त्वं सर्वं देहीति तु निगदिते कस्य हास्यं न वा स्यात् विश्वेशं मां द्रुपदमिह किं याचसे बालिशस्त्वं सर्वां भूमिं वृणु किममुने त्यालपक्त्वां सदृप्यन् यस्मादर्पात् त्रिपदपरिपूर् त्यक्षमशेफवादान् भन्दं च सा भगमदधतर्होऽपि काढोपशान्त्यै पादत्रय्या यदि न मुदितो विष्टपैर्नापि दुष्येत् इत्युक्तेऽस्मिन् वरद भवते धातुकामे ततोऽयं दैत्याचार्य सवकलु परीक्षार्थिनः प्रेरणार्थं मामादेयं हरिरयमिति व्यक्तमेवाबभाषे याचत्येवं यदि स भगवान् पूर्णकामोऽस्मि सोऽहं दास्यं येवे स्थिरमिति वदन् काव्यशब्दोऽपि दैत्यः विन्ध्यावल्या निजदयितया तत्तपाध्याय तुभ्यं चित्रं चित्रं सकलमपि स प्रार्पयेतोयपूर्वं निस्सन्देहं दितिकुलपतौ त्वय्यक्षेषार्पणं तद् व्यातन्वाने मुमुचुरुषयत् सामराः पुष्पवर्ष्मं दिव्यं रूपं तव च ददिधं पश्यतां विश्वभाजाम् उच्चैरुच्चैरवृदधवधि कृत्य विश्वाण्डभाण्डं त्वत्पादाग्रं निजपदगतं पुण्डरीकोद्भवोऽसौ कुण्डितोयैरसि चदपुनात् त्यज्जलं विश्वलोकान् हर्षोत्कर्षात् सुबहुननृते केचरैरुत्सवेऽस्मिन् भेरिं निघ्नन् भुवनमचरत् जाम्बवान् भक्तिशाली तावद्दैत्या स्वनुमतिमृते भर्तुरारब्धयुद्धात् देवोपेतैर्भवदनुचरैः सङ्गधा भङ्गमापन् कालात्मायं वसति पुरतो यद्वशात् प्राग्जितास्मत् किं वो युद्धैरिति बलिगिरा तेतपातालमापुः पाशैर्बद्धं पदकपतिना दैत्यमुच्चैरवादीत् तार्तीयिकं दिश मम पदं किं न विश्वेश्वरोऽसि पादं मूर्ध्नि प्रणय भगवन् नित्यकम्पं वदन्तं प्रह्लादस्तं स्वयमुपगतो मानयन्नस्तवीत्वां तर्पोचित्यै विहितमखिलं दैत्यसिद्धोऽसि पुण्यैर्लोकस्तेस्तु त्रिदिव विजयी वासवत्वं च पश्चात् मत्सायुज्यं भज च पुनरेत् यन्वगृह्णा बलिं तं विप्रैः संतानितमकवर पाहि वातालयेश। सर्वत्र गोविन्दनामसङ्कीर्तनं गोविन्द गोविन्द।